पुरुषसूक्तम् ॐ तच्चैयोरावृणीमहे घातुं यज्ञपतये दैवी स्वस्थिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपाट् स भूमिं विश्वतो वृत्ता अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उथामृतत्वस्येषानग यदन्येनातिरोहति एथावानस्य महिमा अथो ध्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादोर्ध्व उतैत्पुरुषः पादोऽस्येहा भवात्पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराध जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुनः यत्पुरुषेण हविषा देवा यज्ञमतन्वत् वसन्तो अस्यासीधाज्यं ग्रीष्मयिद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानः अभत्नन् पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमघ्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्याज्ञात् सर्वभूतः संभृतं पृष्ठदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः रचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मा यजुस्तस्मादजायत तस्मादश्व अजायन्त ये केचोभयधतक गावो अजग्निरे तस्मा तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखं किमस्य कौ भावो का भूरूपाद उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृतः ऊरूतदस्य यद वैश्यः पद्व्यागुं श्रोद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीष्णो द्यौः समवर्तत पद्भ्यां भूमिरिदिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्य मुधा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः थानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्या शन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यै रसाश्च विश्वकर्मणः समवर्ततादि
तस्य त्वष्टा विदधा ध्रूपमेति तत्पुरुषस्य विश्वमाचार माघ्रे वेदाहमेतं पुरुषं महातम् आदित्यवर्णं तमसः परस्ता तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्वे अन्तः अजायमानो बहुधा विजायते तस्य धीरः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जन्यन्तः देवा अग्रे तदब्रुवन् यश्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे क्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मनिषान् अमुं मनिषान् सर्वं मनिषान् तच्चैयोरावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णो अस्तु द्विपदे षण्चतुष्पदे